ओम मध्यपूर्वचरिते मंगलमशेरवतिष्ठामुन्नतिरौ प्राचीनाभीतजलमानस्य पितुः प्रारसंवत्सरिकमृताः क्षाणश्राद्धे पितृपितामह प्रपितामहानां कौण्डिन्यसगोत्राण सुन्दररामारावेश्वर नारायणप्येश्वर दानप्येश्वर शर्मणावसृद्रार्चरूपाणां शाश्वत स्वर्गारि पुण्यलोकबलाभाप्यर्थं प्रारसंवत्सरिकमृताः क्षाणश्राद्धीय सव्यण्डेषु नीर्मुटुकोणबाबूपवीति तिलोरकपिण्डप्रदानं कर्षके पिण्डदानदे सेहर्द्रेणानुलिप्य अपामेध्यं यज्ञलघुंसते भगुंसवंस्तमे आच्छयत्ता भौमारुषञ्जीवान् शरदशरम् आच्छनत्ति अपहतासुरार्क्षागंसि पिशाचावेन शतवेरमुद्धृत्या शुन्धन्तां यजमानस्य पितरः वसुरूपा शुन्धन्ता पितामह रुद्ररूपा शुन्धन्ता प्रपितामह आर्त्यरूपाः आडन्तपितरो मनोजवसः सकृदाच्छन्नं बर्हिरोरुणामृतस्योनं पितृभ्यस्तावराम्यहमस्मिन् सेरन्तु मे पितरः सोम्याः पितामह प्रपितामहाश्चानुगैः सह एतत्ते रमानस्य पिता कौण्डिन्यसगोत्रः सुन्दररामारावेश्वरशर्मणस्वरूपैः सत्त्वामनगच्छन्तिरेभ्यश्च अजं पिण्डहरस्मै दे स्वधा नमः गजायां दत्तमस्तु पितामह कौण्डिन्यसगोत्रः नारायणप्येश्वरशर्मणरुद्ररूपे सत्त्वामनगच्छन्तिरेभ्यश्च अजं पिण्डहरस्मै दे स्वधा नमः गजायां दत्तमस्तु प्रपितामह कौण्डिन्यसगोत्रः दानप्येश्वरशर्मणार्चिरूप ये सत्त्वामनगच्छन्तिरेभ्यश्च अजं पिण्डहरस्मै दे स्वधा नमः गजायां दत्तमस्तु पिण्डशेषं पिण्डानामपरिणधारा जन्मे माता परामारयच्चचाराणनं व्रतं तन्मे रेरः पिता वृन्दामावरण्योपपद्यतां पितृभ्यस्वरा नमः पितामहेभ्यस्वरा नमः प्रपितामहेभ्यस्वरा नमः अक्षन् पितरोतीतु बन्तपितरो मे मृदन्त पितरोतीतु बन्तपितरः परेदपितरः सौम्याः ये समानाः समनतः पितरोरमराज्ञे तेषां लोकस्वधा नमो ऋग्नो देवेषु कल्पतां एष दाताः सवनसो जीवाजीवेषु मामकाः तेषागुश्रीरमधिकल्पतामस्मिन्लोकेशलगं समाः मार्जयन्ता जनमानस्य पितरः वसुरूपाः मार्जयन्ता पितामह रुद्ररूपः मार्जयन्ता प्रपितामह आर्त्यरूपाः एतत्तेरमानस्य पिता कौण्डिन्यसगोत्रः सुन्दररामारावेश्वरशर्मणस्वरूपांश्वा पितामह कौण्डिन्यसगोत्रः नारायणप्येश्वरशर्मणरुद्ररूपांश्वा प्रपितामह कौण्डिन्यसगोत्रः दानप्येश्वरशर्मणार्च्यरूपांश्वा यजमानस्य पितरः अभ्यङ्क्ष्व पितामह अभ्यङ्क्ष्व प्रपितामह अभ्यङ्क्ष्व पितरः मारोष्ट पितामह मारोष्ट प्रपितामह मारोष्ट वासरोरसाञ्छत्वा पिण्डेषु न दधाति नमस्कारा एते मन्त्राः नमावः पितरोरसा जन्मावः पितरस्सुष्मा जन्मावः पितरो दीवा जन्मावः पितरस्वधारी नमावः पितरो मण्डवे नमावः पितरो घोराड पितरो नमो भो यहेरस्मिन् लोके स्तरुष्मागुस्तेनु येऽस्मिन् लोके महान्तेनु यहेरस्मिन् लोके स्तरूढन्तेषामतिष्ठा भूरास्तरे येऽस्मिन् लोके हन्तेषां वतिष्ठो भूरासं गृहान्नः पितरोर्तसरोवः पितरोद्रेष्मावूर्जं वहन्ति रमृतं घृतं परः कीलालं परश्रुतं स्वधास्ततर्पैतमे पितॄन् प्रवाहयति तृप्यत उत्तिष्ठ पितरः प्रेतशूराडमस्य बन्धावनभेता पुराणं दत्तास्माडुद्रविणं यच्च भद्रं प्रणो ब्रूताद्भागदां देवतासु प्रवाहणीयमृगु परेर्पितरः सौम्यागम्भीर